तस्मादजायत ततः पुरुषयज्ञाधिगावोऽश्वाश्चोपयोदरः जज्ञिरे चावयस्तस्मान् न हि यज्ञः पशुं विना यज्ञन्तं बर्हिषि प्रोक्षन् सृष्टेः पूर्वं हि पूरुषम् चातन्देवाय चन्दर्षयः साध्यकाश्च ये यदतुः पुरुषै यद्धिगतिहाचव्यकल्पयत् मुखं बाहूर्पादाश्च विविधौ यस्य कल्पितम् पुरुषस्य मुखं ब्रह्मक्षत्रमेकस्य बाहवः ऊर्वो वैश्यो भगवतः पद्भ्यां शूद्रोऽभ्यजायत मनसश्चन्द्रमा जातः सूर्यश्चक्षोरजायत श्रोत्रात् प्राणश्च वायुश्च मुखादग्निरजायत ऊर्लोकः कल्पितः पद्भ्यां भुवर्लोकोऽस्य नाभितः स्वर्लोकः यज्ञन्तं बर्हिषि प्रोक्षन् सृष्टेः पूर्वं हि पूरुषम् चातन्देवाय चन्दर्षयः साध्यकाश्च ये यदतुः पुरुषै यद्धिगतिहाचव्यकल्पयत् मुखं बाहूर्पादाश्च विविधौ यस्य कल्पितम् पुरुषस्य मुखं ब्रह्मक्षत्रमेकस्य बाहवः